ॐ अग्निपशुः पशुरासीत् आसीत्तेन तेनायजन्त अयजन्तसः स एतं लोकं लोकमजयतु अजयद्यस्मिन्नो यस्मिन्नग्निः अग्निः सः स ते लोकः लोकस्तं तञ्जेष्यसि जेष्यस्यथा अथवा जिघ्रवायुः वायुः पशुः पशुरासीत् आसीत्तेन तेनायजन्त अयजन्तसः स एतं लोकं लोकमजयतु अजयद्यस्मिन्नो यस्मिन् वायुः वायुः सः स ते लोकः लोकस्तस्मात् त्वान्तः अन्तरेष्यामि यदि नावजिघ्रसि अवजिघ्रस्यादित्यः अवजिघ्रसीत्यवजिघ्रसि आदित्यः पशुरासीत् आसीत्तेन तेनायजन्त अयजन्तसः स एतं लोकं लोकमजयतु अजयद्यस्मिन्नो यस्मिन्नादित्यः आदित्यः सः स ते लोकः लोकस्तं तञ्जेष्यसि यद्यवजिघ्रसि अवजिघ्रसीत्यवजिघ्रसि।